आपत्यस्य च तद्धिते आपत्यस्य च तद्धिते अनाति इति अस्ति। तत्र सूत्रं पश्यामः। आपत्यस्य च तद्धिते अनाति इति चतुष्पदं सूत्रं। तत्र अनुवृत्ति अस्ति, किञ्चित् कुत्रचित् अनुवृत्ति अस्ति। तत्र अनाति इति चेतः तत्र अनाति अनाति इत्युक्ते न अतिपरे इति अर्थः। न अति अनाति। ठेलोपो अकद्रुवा इति सूत्रं तस्मात् लोप इत्यनुवर्तते। एक यकारस्यापि अनुवृत्ति अस्ति तत्र। तत्र सूत्रे मनोरमायाम् अस्ति तत्सर्वं। तानि सूत्राणि सन्ति, भवन्तः पुनः द्रष्टुं शक्नुवन्ति। अनादि इति चेतः ठेलोपो अकद्रा इत्यतः लोप इत्यनुवर्तते। सूर्यतिष्य इत्यतः य इति षष्ट्यन्तम् अनुवर्तते। हलस्तद्धितस्य इति सूत्रात् हल इति पञ्चम्यन्तम् अनुवर्तते। एवम् अनुवृत्तिः अस्ति। तत्र के शब्दाः अनुवर्तन्ते? लोपः, यः, अनन्तरं हल इति शब्दत्रयस्य तत्र अनुवृत्ति अस्ति। ह्याङ्गाधिकार तत्र एवमस्ति। अत्र यकारस्य लोपविधायकं सूत्रमस्ति एतत्। यकारस्य हलः परस्य अपत्ययकारस्य लोपः स्यात् तद्धिते परे न तु आकारे इति अस्ति। न तु आकारे इति अर्थात् आकारः मा भवेत् इति, न तु आकारे। आतिथि अनाति अस्ति खलु। अनादि इत्युक्ते किमस्ति? अनादि इत्युक्ते न आति, अनाति। आति इत्युक्ते आत्परे, आकारे परे तपरकरणम्। आकारे परे आति अस्ति, अति नास्ति। अति अस्ति चेत् अनति इत्येव भवति। अनाति अस्ति, अनाति इत्युक्ते आत्परे, आत्परे। आति आति इत्युक्ते दीर्घाकारः। आत्परे न आत्परे अनाति। आकारः न भवेत् तत्र अग्रे इति। अनाति न तु आकारे परे इति। पुनरेकवारं सूत्रार्थं पश्यामः। हलः परस्य अपत्ययकारस्य लोपः स्यात् तद्धिते परे, तद्धितप्रत्यये परे न तु आकारे। आकारः न भवेत्, आकारप्रत्ययः न भवेत् इति तस्य आशयः। तत्र उदाहरणम्, इदानीं वयम् उदाहरणं पश्यामः। तर्हि एकैकं वयं पश्यामः। अत्र गार्गीयाः इति किञ्चित् दीर्घा प्रक्रिया एषा। गार्गीयाः इति उदाहरणं। गार्गीयाः इति शब्दस्य कः अर्थः? गोत्रापत्यानां छात्रगणः। गर्गाणाम् इति। गर्गाणाम् इत्युक्ते गर्गस्य अपत्यं, गर्गगोत्रजाः इत्यर्थः। गर्गगोत्रजाः इति तेषां छात्राः गार्गीयाः। गर्गगोत्रे ये सन्ति गर्गगोत्रीयाः तेषां छात्राः गार्गीयाः। ज्ञातम्? क्रियां पश्यामः। तर्हि आरम्भतः करणीयम् अस्माभिः। गर्गस्य गोत्रापत्यानि इति आरम्भं कुर्मः। गर्गस्य गोत्रापत्यं, गर्गस्य गोत्रे जाताः इत्यर्थे गर्गस्य गोत्रापत्यानि। गर्गादिभ्यो यञ् इति सूत्रं भवति। तत्र किं सूत्रं भवति? गर्गादिभ्यो यञ्। एतदपि सूत्रं वयम् अग्रे पठामः।
गर्गादिभ्यो यञ् इति अपत्यप्रत्ययं यञ्। तर्हि गर्गादिभ्यो यञ्, गर्गा प्लस यञ्, गर्गा प्लस यञ्, गर्गा प्लस यञ् ञकारस्य इत् भवति, यकारः अवशिष्यते, आदिवृद्धि, तो क्या हो जाएगा? आदिवृद्धि गार्ग य, गार्ग य। तो यदि भवन्तः अपि किञ्चित् एकं पुस्तके कृत्वा कृत्वा गच्छन्ति चेत् भवतामपि सरलं भवति। गार्ग एतत् केवलं केवलं वेदान्तश्रवणम् इव न भवति, अथवा प्रक्रियाविषयः अस्ति, एतदेकं प्रायोगिकविषयः। तेन कारणेन भवतां कृपया ये छात्राः अत्र उपविष्टाः, अहं द्रष्टुं न शक्नोमि, पुस्तकं भवतु पुरतः, यद् यत् प्रक्रियाम् अहं वदामि तत् कृपया लिखन्तु, अन्यथा तेन कोऽपि लाभः नास्ति, अन्यथा तत् अप्लिकेशन् अवगन्तुं न शक्नुवन्ति। सो गर्ग गार्ग य, गार्ग य, यस्य इति चैत्य अकारलोपः। सो गार्ग य, गार्ग य। अनन्तरं गार्ग्य इति अभवत्, तत्र रूपम् अभवत् गार्ग्य इत्युक्ते, गार्ग्य इत्युक्ते इदानीं कः अर्थः? गार्ग्य शब्दस्य अर्थः गर्गस्य गोत्रापत्यं। तर्हि तस्य बहुवचने गार्ग्याः इति, गार्ग्याणां गार्ग्य इति अभवत्, गार्ग्य इति अभवत्। पुनः गार्ग्य इति शब्दस्य पुनः एक विशेषः अस्ति। गार्ग्य शब्दस्य किं भवति? जस् प्रत्ययः यदा भवति बहुवचने, गार्ग्य शब्दस्य जस् प्रत्ययः, गार्ग्य इति एकवचनं, तस्य बहुवचने गार्ग्य शब्दात् जस् प्रत्ययः भवति। तर्हि तत्र किं भवति इत्युक्ते, गार्ग्य शब्दस्य यत्र बहुवचनविवक्षा भवति तत्र किं भवति इत्युक्ते, तत्र यः यञ् प्रत्ययः आगतः अस्ति, तद्धितप्रत्ययः, तस्य लुक् लोपः भवति, तस्य लुक् लोपः भवितुमर्हति। केन सूत्रेण? यस्कादिभ्यो गोत्रे इति एकं सूत्रमस्ति। किं सूत्रमस्ति? यस्कादिभ्यो गोत्रे इति सूत्रेण किं भवितुमर्हति? गार्ग्यशब्दस्य बहुवचनविवक्षायां, गार्ग्यशब्दस्य बहुवचनविवक्षायां तत्र किं भवति? यकारस्य लोपः, यकारस्य तत्र यञ् प्रत्ययस्य लोपः भवितुमर्हति, लुक् लोपः भवितुमर्हति। ज्ञातं? तर्हि तस्य लुक् लोपस्य निषेधः क्रियते गोत्रे अलुकचि इति सूत्रेण। पश्यतु, तत्र किमुक्तम्? अजादौ प्राग्दीव्यतीये विवक्षिते, इतोपि अग्रे अजादि प्राग्दीव्यतीय प्रत्ययस्य विवक्षा भवति तत्र। इदानीम् अस्माकं विवक्षा अस्ति, स्वयम् अस्माकं विवक्षा का अस्ति? गर्गाणां छात्राः इति विवक्षा, गर्गाणां छात्राः इति विवक्षा। वृद्धा, तत्र वृद्धाच्छः इति सूत्रम्। भवतः गार्ग्य शब्दमेव हस्ते स्थापयन्तु। भवतां हस्ते इदानीं कः शब्दः अस्ति? गार्ग्य इति शब्दः। परन्तु एतत्तु अर्थभागः भवति। वयं कस्य विग्रहं कर्तुं, कस्य रूपनिष्पत्तिं कर्तुं गच्छामः? अस्माकं लक्ष्यं किमस्ति? गार्गीयाः, गार्गीयाः अर्थात् गर्गाणां गोत्रापत्यं, सोरि, गर्गाणां इति अस्ति। तर्हि अर्थभागः सम्पन्नः। इदानीम् अस्माकं हस्ते कः शब्दः अस्ति? गार्ग्य। इतोपि अग्रे कः प्रत्ययः भवेत्? छप् प्रत्ययः, वृद्धाच्छः, वृद्धाच्छः इति छप् प्रत्ययः भवति। छप् प्रत्ययस्य ईय आदेशः भवति। तर्हि गार्ग्य ई भवति।
गार्ग्य ईय पश्यतु तर्हि एतत् अजादिप्रत्ययः अस्ति ईय इति अजादिप्रत्ययः अस्ति राइट ई अस्ति खलु तर्हि अस्माकं विवक्षा इदानीं किमस्ति अजादिप्रत्ययस्य विवक्षा अस्ति अजादिप्रत्ययः भवति खलु अग्रे ईय इति अजादिप्रत्ययस्य विवक्षा अस्ति इति कृत्वा किं भवति गोत्रे अलुकचि इति सूत्रेण तत्र किं तत्रत्य लुक् लोपस्य निषेधः क्रियते कस्य लुक् लोपस्य गार्ग्य शब्दस्य यकारस्य लुक् अर्थात् तत्र गार्ग्य शब्दस्य गोत्रप्रत्ययस्य लुक् लोपः निषिध्यते केन सूत्रेण गोत्रे लुगचि अलुगचि तदेव सूत्रार्थं तत्र किमुक्तम् अजादि प्राग्दिव्यतीये विवक्षिते यत्र भवतां मनसि तादृशी विवक्षा भवति कीदृशी विवक्षा अजादि प्राग्दिव्यतीय विवक्षा यत्र भवति तत्र किं न भवति गोत्रापत्य प्रत्ययस्य लुक् लोपः न भवति इति तस्य सूत्रस्य प्रवृत्ति अभवत् अन्यथा तत्र यण्य प्रत्ययस्य लुक् लोपः भूत्वा गर्गाः इति रूपं भवति स्म तत्र मूलतः एवं रूपमस्ति गार्ग्यः गार्ग्यौ गर्गाः इति सिद्धरूपं कथमस्ति गार्ग्यः सर्वं बहु टेक्निकल् अस्ति वयम् इदानीं वयम् अत्र 20 जनाः वा 16 जनाः उपविष्टाः मम पृच्छतु प्रक्रिया सिद्धरूपम् एवमेव वदति गार्ग्य शब्दस्य सिद्धरूपं वदतु इति वदन्ति चेत् किं वदन्ति भवन्तः गार्ग्यः गार्ग्यौ गार्ग्याः इति वदन्ति एकोऽपि गर्गाः इति न वदन्ति अहं वदामि गार्ग्यः गार्ग्यौ गार्ग्याः इति वदन्ति तथा नास्ति गार्ग्यः गार्ग्यौ गर्गाः इति भवति तस्य तत्र किमर्थम् इत्युक्ते बहुवचने यत्र बहुवचनं भवति तत्र यस्कादिभ्यो गोत्रे इति सूत्रम् यस्कादिभ्यो गोत्रे इति सूत्रेण तत्र किं भवति यकारस्य लोपः यस् तर्हि तस्य लुक् लोपस्य निषेधः कृतः गोत्रे अलुगचि इति सूत्रेण इदानीं कनेक्षन् अभवत् इदानीम् अभवत् अर्थात् यास्कादिभ्यो गोत्रे इति सूत्रेण यः लुक् लोपः अपत्य प्रत्ययस्य गोत्रापत्य प्रत्ययस्य भवति स्म तस्य लुक् लोपस्य निषेधः कृतः गोत्रे अलुगचि इति सूत्रेण अन्यथा तत्र गर्गाः इति भवति गर्गाः इति न भवन्ति गर्गाः भवन्ति कारणं यज्ञ गच्छति चेत् निमित्तापाये नैमित्तिकस्यापि अपायः इति नियमः यदा आदिवृद्धिः अस्ति गार्ग्य इत्यत्र आदिवृद्धिः अस्ति तदा आदिवृद्धिः केन कारणेन केन निमित्तेन यज्ञप्रत्यय निमित्तेन यदि यज्ञप्रत्ययस्य तत्र लुक् लोपः भवति चेत् तन्निमित्तेन आगतस्य आदिवृद्धेः अपि अपायः भवति तस्य कृते एकं वाक्यं निमित्तापाये नैमित्तिकस्यापि अपायः इति अस्ति यत्र निमित्तं नश्यति तर्हि नैमित्तिकमपि नश्यति निमित्तं गच्छति नैमित्तिकमपि गच्छति यद्भावे तद्भावः यदभावे तदभावः इति अस्ति यद्भावे तद्भावः यदभावे तदभावः न्यायछात्राः एतद् इतोपि अवगन्तुं शक्नुवन्ति तत्र अग्रे गच्छामः तर्हि इदानीम् अस्माकं हस्ते किं रूपमस्ति गार्ग्य इत्येव अस्ति गार्ग्यशब्दः वृद्धाच्छः इति सूत्रेण छ प्रत्ययः गार्ग्य छ
गार्ग्याच्छ च प्रत्ययस्य आयनेयीनीय सूत्रेण ईय आदेशः गार्ग्य ईय गार्ग्य ईय। इदानीम् अस्माकम् अग्रिमं सूत्रं कार्ये भवति आपत्यस्य च तद्धिते अनाति इति सूत्रम्। किमस्ति? आपत्यस्य च तद्धिते अनाति। भवन्तः गार्ग्य शब्दं स्वीकरोतु। गार्ग्य शब्दस्य विवरणं करोमि। गार्ग्य शब्दे अन्तिमः स्वरः अकारः, स्वरात् पूर्वं यकारः, यकारात् पूर्वं गकारः। एतद् वर्णत्रयं पश्यतु। किं किम् अस्ति? गकारः, यकारः, यकारः, यकारोत्तर अकारः। तदनन्तरम् अजादिप्रत्ययः, स्वरादिप्रत्ययः ईय। ईय इति स्वरादिप्रत्ययः। तत्र पश्यतु, हलः परस्य अपत्ययकारस्य। गार्ग्य शब्दे गकारः हल् अस्ति, गकारोत्तर यकारः, यकारः अपत्यप्रत्ययः अस्ति, गार्ग्य यञ् प्रत्ययः अस्ति यकारः, तर्हि अपत्यप्रत्यय यकारः सः। तो हलः परस्य अपत्ययकारस्य, अर्थात कौन सा शब्द कः शब्दः तत्र? यकारः परस्य अपत्यप्रत्ययः अस्ति खलु यकारः, तस्य यकारस्य लोपः स्यात् तद्धिते परे। तद्धिते परे अस्ति, ईय परे अस्ति, तद्धिते परे। अनन्तरं न तु आकारे परे। अत्र आकारः परे नास्ति, अत्र आकारः परे नास्ति। तेन कारणेन तत्र किं भवति? तत्र यकारस्य लोपः भवति। तर्हि किं भवति? गार्ग इति भवति। यकारस्य लोपः भवति। गार्ग्य इत्यत्र यः यकारः अस्ति तस्य यकारस्य लोपः। तर्हि गार्ग ईय, गार्ग ईय। आद्गुणः इति सूत्रेण तत्र गुणः भवति। गार्गी क्षम्यतां ईय ईय यस्य इति च इति अकारलोपः भवति। तर्हि गार्ग ईय, गार्गीय इति शब्दः। यस्य इति च इति अकारलोपः, गार्ग ईय, गार्गीय। बहुवचन विवक्षा। तत्र विग्रहवाक्यं किमासीत्? गर्गाणां छात्राः इति बहुवचन विवक्षा। तेन कारणेन तत्र बहुवचने किं भवति? गार्गीय, गार्गीय जस्। अन्य प्रक्रिया भवन्तः जानन्ति। गार्गीयाः इति भवति। तत्रापि दलप्रयोजनं प्रतिपादयति। प्राग्दीव्यतीये इति किम्? प्राग्दीव्यतीये इति किमर्थम् इति तत्र अपत्याहार प्राग्दीव्यतीये इति किमर्थम् इति प्रश्नः। तत्पूर्वं तत्र उक्तम् अस्माभिः। प्राग्दीव्यतीये इत्यस्य लाभः कः इत्युक्ते गर्गेभ्यो हितम् इत्यत्र पश्यतु। गर्गेभ्यो हितम् इत्यत्र तत्र किं नास्ति? तत्र एतत् प्राग्दीव्यतीयेति किम् इति पूर्वसूत्रस्य दलप्रयोजनमस्ति। गोत्रे अलुगचि, गोत्रे अलुगचि इत्यत्र प्राग्दीव्यतीये इति पदमस्ति। तस्य पदस्य दलप्रयोजनम् अत्र प्रतिपादयति। कुत्रत्य? गोत्रे अलुगचि इति सूत्रार्थे। पश्यतु एकवारं तत्र पश्यतु एषः शब्दः प्राग्दीव्यतीये इति। प्राग्दीव्यतीये एतस्य दलप्रयोजनं तत्र प्रतिपादयति। सूत्रे प्राग्दीव्यतीय अर्थेन किं भवति? तत्र तदस्ति इति कृत्वा तत्र लुक्लोपस्य निषेधः भवति, अन्यथा लुक्लोपस्य निषेधः न भवति। तेन किं भवति? तत्र पश्यतु, गर्गेभ्यो हितम् इति भवति। गर्गेभ्यो हितम् इति तत्र किं तत्र प्रत्युदाहरणं दत्तमस्ति। गर्गेभ्यो हितम्
गर्गेभ्यो हितम् इत्यत्र किं नास्ति? प्राग्दिव्यता प्रत्ययः नास्ति। तत्र प्राग्दिव्यतीय अर्थः तत्र प्राग्दिव्यतीय अर्थः पुनः अग्रे विवक्षा नास्ति, तत्र तदेव समाप्तं तत्र। तेन कारणेन गार्गीयम् इति रूपं भवति, तत्र प्राग्दिव्यतीय अर्थः नास्ति। गर्गेभ्यो हितम् इति अस्ति, हितम् इति प्राग्दिव्यतीय तत्र न भवति। तेन कारणेन तत्र किं नास्ति, तत्र अयं लुक्लोपः न भवति। हितम् इति यदस्ति तद् तद् प्राग्दिव्यतीय अर्थे न भवति। प्राग्दिव्यतीय अर्थवन्तः जानन्ति, तेन दीव्यति खनति जयम् इति तावत्पर्यन्तं यदस्ति तावदेव प्राग्दिव्यतीयमस्ति। तस्य हितम् इति प्राग्दिव्यतीयेषु अर्थेषु न भवति, तत्ततः बहिरस्ति। तेन कारणेन तत्र किं न भवति, यज्ञप्रत्ययस्य तत्र किं लुक्लोपः तत्र न लुक्लोपः भवति, तत्र अलुक् नास्ति। अलुक् नास्ति, गोत्रविवक्षितम्। एवम् एवं गार्गीयम् इति रूपं भवति। गर्गेभ्यो हितं गार्गीयम्। अग्रिममस्ति गर्गेभ्यः आगतम् इति। अचि इति किमर्थम्? अचादिप्रत्यये, अजादौ प्राग्दिव्यतीये सेम् तत्रत्य पदप्रयोजनमेव एतत्। अजादौ अजादौ इति एतदस्ति। अजादौ इति किमर्थम्? अजादौ प्रत्यय सेम् पूर्वमपि अस्माभिः दृष्टं तदेव। अत्र रूप्यप्रत्ययः अस्ति। रूप्यप्रत्ययः कीदृशः नास्ति? अजादी नास्ति, अजादी नास्ति इति कृत्वा अत्रापि लुक्लोपः निषेधः नास्ति, अलुक् नास्ति इत्युक्ते लुक् भवति। तत्र गर्गेभ्यः आगतं गर्गरूप्यम् इति अस्ति। तत्र आदिवृद्धिः न भवति, कारणं रूप्यम् इति प्रत्ययः, तेन कारणेन गर्गरूप्यम्। गर्गेभ्यः आगतम् इति अर्थात् गर्गस्य गोत्रापत्येभ्यः आगतम् इति। गर्गेभ्यः आगतं गर्गाः इति। गर्गाणां गर्गस्य गोत्रापत्यानि इति बहुवचने गर्गाः। गर्गेभ्यः इत्युक्ते गर्गकुलजाताः इत्यर्थः। गर्गकुलजाताः इति गर्गाः। तर्हि गर्गेभ्यः आगतं, गर्गेभ्यः आगतम् इति गर्गरूप्यम्। तत्र गर्गाः तत्र एवं समानं भवति इति गर्गरूप्यम् इति अस्ति। इति एतावदस्ति। तर्हि अद्य अस्माभिः दृष्टसूत्राणाम् एकवारं पुनस्मरणं कुर्मः। एतस्मिन् प्रकरणे प्रथमं सूत्रं स्त्रीपुंसाभ्यां कंस्नजो भवनात् दिगोः लुगनपत्ये, तदनन्तरं दृष्टवन्तः गोत्रे अलुगचि, तदनन्तरम् अग्रिमं सूत्रम् अपत्यस्य अद्धिते अनाति अग्रिमं सूत्रम्। तदनन्तरसूत्रं यूनि लुक् इति सूत्रमस्ति। तत्सूत्रं वयं श्वः पश्यामः। अद्य वयम् अत्र समापयामः। द्वित्रि इतोपि कानिचन सूत्राणि एवं किञ्चित् दीर्घविवरणानि भवन्ति। तदनन्तरं पुनः सामान्यतः एवमेवं प्रत्ययाः भवन्ति। परन्तु एते सर्वे शब्दाः वस्तुतः नित्योपयोगिनः शब्दाः। अनन्तरं कथं शब्दव्युत्पत्ति भवति, नवीनशब्दनिर्माणं कथं करणीयम् इत्यादि विषयेपि तद्धितप्रत्ययस्य अत्यन्तं माहात्म्यमस्ति इति अद्य वयम् अत्र इदानीं समापयामः। कोऽपि वा भवतु अद्य द्वित्रि प्रक्रियाः आगताः सन्ति। भवन्तः तद् गणं पश्यन्तु। गणे अस्मच्छात्राः तत् स्थापयन्तः सन्ति। यदि भवतां प्रक्रियाविषये कस्यापि संशयः अस्ति ततः भवन्तः द्रष्टुं शक्नुवन्ति। तर्हि एवमस्ति। अद्य केचन बहु न्यूनाः दृश्यन्ते।